नमो भगवते वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः बन्धुस्नेहं विजह्यां तव हि करुणया दोयुभावेशिदात्मा सर्वं त्यक्त्वा चरेयं सकलमभिजगल् वीक्षमायाविलासम् नानात्वाभ्रान्तिजन्याल् सदि खलु गुणदोषा बोधे वा व्यासेथो वा कथं तौ त्वयि निहितमदेशम्यबुद्धे शुतृष्णालोपमात्रे सददगदधियोजन्दवसन्द्यनन्द तेभ्यो विज्ञान वत्वान पुरुष इह वरस्त जनें दुल्ल स्यात् तत्राप्यात्मात्मना स्यान् सुखुर्ध स्मरति यस्तोहीनस्त जेदा तापोच्छित्थे रुभायं स्मरदिल् सहि सुखन्स्वात्म ैव नहि गुरुं लोकवृत्ते विभूमन् सर्वाक्रान्ता विभूमिर् नहि चलति दद कल्क्षमां शिक्षयेमीश तत्तन्विषयपरिजये प्रसक्तिं समीरा व्याप्तत्वं चात्मनो मे गगनगुरुवशात् धातुले सुच्यस्याम् पावनोऽहं मधुर उदव वल्वनि वल्मास्महन्नाम् सरुवा नीनो विदोशं ताजुषुद विवमाम् सरुवभूधेशवेयाम् पुष्टि नष्टि कलानम् सशिने इभदनो नात्मनो स्नेहान् व्याधात्तपुत्रप्रणयमृदकबोधायितोमास्म भुवन् सहेय क्षुधमभिषयुवल् सिन्धुवल् मा पप्तं ज्योषिदादौ शिहिनिशलभवल् भृङ्गवल्सारभागी भूयासं किन्तु तद्वद्धनजयनवशाल् माहमीश प्रणेशम् मा बध्या सन्द्या यजैव वशया नार्जयेयं धनौघं हर्ता न्यस्तं हि मा